ऋङ्गेशवाय सुमनाय सम्भवाय सङ्गविन्नाय नमः विष्णुनिर्वामनान् नमः श्रीधरान् महावृषिकेशन् पद्मनाभ नमः दामोदरान् नमः सङ्घर्षान् नमः सङ्गप्रद्युम्नान् नमः अनिरुद्धान् नमः पुरुषोत्तमाय नमः अदोक्षदान् नमः विष्णुमान् मच्छदान् नमः जनार्दनोपेन्द्रान् मरे श्रीकृष्णाय नमः दैवीगतन्द्रप्राणविनियोगः ॐ भोः ॐ स्वा ॐ महा ॐ जनः ॐ तपः ॐ सत्यं सत्यवेदवर्ण्यं भर्गो देवस्य धीमहि देवो यो न प्रचोदयात् मापो ज्योते रसोऽमृतं ब्रह्मः दूर्भवस्वरन्वाद्भंशेश्वरे अद्य प्राणकप्राणविग्रहः गर्जमुद्दीते भरतवर्षपदकण्डमेरोड दक्षिणदिग्भागे ईशरस्वायुक्लेशे श्रीकृष्णः गोदावरीमधुरेश्वरमुहूर्तारे भगवान् संवत्सराणां मध्ये रोदिनाम संवत्सरे स्वानुनमा शान्तितो शुभवास्पशुधर्मकरणे एवं रन्द्रविशिष्टायां शुभासितो श्रीमान् श्रीमदात्मन्योरः पुनर्विहेगातमध्यागातमध्य दैवे सहस्रस्नाश्रमानुषेभ्यः शङ्करस्पतवांशान् देशान् देशान् देहम् आश्राक्षसहस्रवारान् भगवान्विष्टाङ्गुलं वृषमेरं रावणितामानसुरोज्झया विश्वपुरवान् समीपा भूतान् सुपादस्यां वृन्दिः पादस्वरः भवात्नः यदक्राजातनाभिः तस्माद्विदानधायिता विराजनुद्भरां विराजविशां प्रतिष्ठां गुरेजनेमीश्वरीं सर्वभूतानन्तानि श्रीगन्धां धारयामि हरिद्राचूर्णां समर्पयामि कुङ्कुमविलेपनां समर्पयामि మీ గోత్రం ఏంది జరప్ల జరప్ల వంశోద్భవం నా పేరు నీ పేరు రాజునాయక్ నామ దేశ భార్య పేరు శోభాబాయి నామ దేశ పిల్లల పేరు శ్రీ తారాచంద్ర నామ దేశ్యాన్ సరిచంద్ర నామ దేశ్యాన్ విలాస నామ దేశ్యాన్ कैलास नाम देहस्यान सह लक्ष्मी नाम देहस्यान पद्मजा नाम देहस्यान भवानी नाम देहस्यान सह कुटुंबानां क्षेम स्थैर्य धैर्य विजयाभिवृद्धं सद्गुरोसायिनाथ देवता सन्निधौ चतुर्चक्रवाहन दुष्टपीडोपचार पूजनं च करिष्ये अक्षंत्र वेसेసి మంచి దండం పెట్టుకోరి నిమ్మకాయ తయారు కింద పెట్టేసి 4 ठीक है ठीक है